अथ श्री हनुमद अष्टाविंशतिनाम स्तोत्रम्। ब्रह्मोवाच। सुन्दरं हनुमान मन्त्रमिदमेव हरीश्वर। ॐ हनुमान अञ्जनासूनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतो वीरः सीताशोकविनाशकः अक्षहन्ता रामशकः रामकार्यधुरन्धरः महौषधगिरेर्हारी वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनो जितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्यकृज्जपतां वरः शिवध्यानपरो नित्यं शिवपूजापरायणः। हनुमान अञ्जनासूनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतो वीरः सीताशोकविनाशकः अक्षहन्ता रामशकः रामकार्यधुरन्धरः महौषधगिरेर्हारी वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनो जितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्यकृज्जपतां वरः शिवध्यानपरो नित्यं शिवपूजापरायणः। हनुमान अञ्जनासूनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतो वीरः सीताशोकविनाशकः अक्षहन्ता रामशकः रामकार्यधुरन्धरः महौषधगिरेर्हारी वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनो जितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्यकृज्जपतां वरः शिवध्यानपरो नित्यं शिवपूजापरायणः। हनुमान अञ्जनासूनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतो वीरः सीताशोकविनाशकः अक्षहन्ता रामशकः रामकार्यधुरन्धरः महौषधगिरेर्हारी वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनो जितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्यकृज्जपतां वरः शिवध्यानपरो नित्यं शिवपूजापरायणः। हनुमान अञ्जनासूनुः। वायुपुत्रो महाबलः। कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः। प्रभञ्जनसुतो वीरः सीताशोकविनाशकः। अक्षहन्ता रामशकः रामकार्यधुरन्धरः। महौषधगिरेर्हारी वानरप्राणदायकः। वागीशतारकश्चैव मैनाकगिरिभञ्जनः। निरञ्जनो जितक्रोधो कदलीवनसंवृतः। ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः। महालिङ्गप्रतिष्ठाता भाष्यकृज्जपतां वरः। शिवध्यानपरो नित्यं शिवपूजापरायणः। हनुमान् अञ्जनासूनुः वायुपुत्रो महाबलः। कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः। प्रभञ्जनसुतो वीरः सीताशोकविनाशकः। अक्षहन्ता रामशकः रामकार्यधुरन्धरः। महौषधगिरेर्हारी वानरप्राणदायकः। वागीशतारकश्चैव मैनाकगिरिभञ्जनः। निरञ्जनो जितक्रोधो कदलीवनसंवृतः। ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः। महालिङ्गप्रतिष्ठाता भाष्यकृज्जपतां वरः। शिवध्यानपरो नित्यं शिवपूजापरायणः। हनुमान् अञ्जनासूनुः वायुपुत्रो महाबलः। कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः। प्रभञ्जनसुतो वीरः सीताशोकविनाशकः। अक्षहन्ता रामशकः रामकार्यधुरन्धरः। महौषधगिरेर्हारी वानरप्राणदायकः। वागीशतारकश्चैव मैनाकगिरिभञ्जनः। निरञ्जनो जितक्रोधो कदलीवनसंवृतः। ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः। महालिङ्गप्रतिष्ठाता भाष्यकृज्जपतां वरः। शिवध्यानपरो नित्यं शिवपूजापरायणः। हनुमान् अञ्जनासूनुः वायुपुत्रो महाबलः। कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः। प्रभञ्जनसुतो वीरः सीताशोकविनाशकः। अक्षहन्ता रामशकः रामकार्यधुरन्धरः। महौषधगिरेर्हारी वानरप्राणदायकः। वागीशतारकश्चैव मैनाकगिरिभञ्जनः। निरञ्जनो जितक्रोधो कदलीवनसंवृतः। ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः। महालिङ्गप्रतिष्ठाता भाष्यकृज्जपतां वरः। शिवध्यानपरो नित्यं शिवपूजापरायणः। हनुमान् अञ्जनासूनुः वायुपुत्रो महाबलः। कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः। प्रभञ्जनसुतो वीरः सीताशोकविनाशकः। अक्षहन्ता रामशकः रामकार्यधुरन्धरः। महौषधगिरेर्हारी वानरप्राणदायकः। वागीशतारकश्चैव मैनाकगिरिभञ्जनः। निरञ्जनो जितक्रोधो कदलीवनसंवृतः। ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः। महालिङ्गप्रतिष्ठाता भाष्यकृज्जपतां वरः। शिवध्यानपरो नित्यं शिवपूजापरायणः। हनुमान् अञ्जनासूनुः वायुपुत्रो महाबलः। कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः। प्रभञ्जनसुतो वीरः सीताशोकविनाशकः। अक्षहन्ता रामशकः रामकार्यधुरन्धरः। महौषधगिरेर्हारी वानरप्राणदायकः। वागीशतारकश्चैव मैनाकगिरिभञ्जनः। निरञ्जनो जितक्रोधो कदलीवनसंवृतः। ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः। महालिङ्गप्रतिष्ठाता भाष्यकृज्जपतां वरः। शिवध्यानपरो नित्यं शिवपूजापरायणः। हनुमान् अञ्जनासूनुः वायुपुत्रो महाबलः। कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः। प्रभञ्जनसुतो वीरः सीताशोकविनाशकः। अक्षहन्ता रामशकः रामकार्यधुरन्धरः। महौषधगिरेर्हारी वानरप्राणदायकः। वागीशतारकश्चैव मैनाकगिरिभञ्जनः। निरञ्जनो जितक्रोधो कदलीवनसंवृतः। ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः। महालिङ्गप्रतिष्ठाता भाष्यकृज्जपतां वरः। शिवध्यानपरो नित्यं शिवपूजापरायणः।